श्री श्रीशारदा भुजङ्गप्रयाताष्टकम् सुवक्षोजकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बां सदास्येन्दुबिम्बां सदा नोष्टबिम्बां भजे शारदाम्बामजस्रं मदम्बां कटाक्षे दयाद्रं करे ज्ञानमुद्रं कलाभिर्विनिद्रां कलापयसुभद्रां पुरस्त्रीं विनिद्रां पुरस्तुङ्गभद्राम् भजे शारदाम्बां मजस्रं मदम्बां ललामाङ्खपालां लसद्गानलोलां स्वभक्तैकपालां यशश्रीकपोलां करे त्वक्षमालां कनत्पत्रलोलां भजे शारदाम्बा मजस्रं मदम्बां सुसीमन्तवेणीं दृशानिर्जितैणीं रमत्कीरवाणीं नमद्वज्रपाणीम् सुधामन्तरास्यां मुदा वेणीं भजे शारदाम्बा मजस्रं मदम्बां सुशान्तां सुदेहां धृगन्ते कचान्तां लताङ्गीमनतािन्त्यां स्मरेत्तापसै सर्गपूर्वस्थितां तां भजे शारदाम्बा मजस्रं कुरङ्गे तुरङ्गे मृगेन्द्रे मृगेन्द्रेखगेन्द्रे मराले मदेभे महोक्षेर्हिढां महत्यां नवम्यां सदा सामरूपां भजे शारदाम्बा मजस्रं मदम्बां ज्वलत्कान्तिवह्निं जगन्मोहनाङ्गीं भजे मानसाम्भोज सुभ्रान्तभृङ्गीं निजस्तोत्रसङ्गीतनृत्यप्रभाङ्गीं भजे शारदाम्बा मजस्रं मदम्बां भवाम्भोजनेत्राज लसन्मन्दहासप्रभावक्त्रचिह्नाम् चलच्चञ्चलाचारुताटङ्कर्णां भजे शारदाम्बा मजस्रं मदम्बाम् इति श्रीशारदा भुजङ्गप्रयाताष्टकम्